आचार्य निमेषद्वयम् आचार्य। आरब्धुं शक्यते। श्री गुरुभ्यो नमः। अस्माभिः विधिः त्रिविधः इति दृष्टम्। प्रकारान्तरेण विधिश्चतुर्विधः भवति। अयम् अन्यादृशः विभागः पूर्वोक्तापेक्षया प्रकारान्तरेण विभागः। उत्पत्तिविधिः, विनियोगविधिः, अधिकारविधिः, प्रयोगविधिः। अपेक्षितं चेत् प्रयोगविधिः पूर्वं पश्चात् अधिकारविधिः इत्यपि क्वचित् निर्दिश्यते, परन्तु उत्पत्तिविधिः, विनियोगविधिः, अधिकारविधिः, प्रयोगविधिः इति चत्वारः प्रकाराः विधेः सन्ति। उत्पत्तिविधिः नाम कः? कर्म स्वरूपमात्र बोधको विधिः। इदं भवद्भिः ज्ञातुं शक्यते वा? कस्यचित् वस्तुनः विषये कश्चित् विशेषः वक्तव्यश्चेत् ततः प्राक् तद् वस्तु ज्ञातव्यमस्ति। तद् वस्तु ज्ञातं चेत् ततः परं तस्य विशेषः वक्तुं शक्यते, अन्यथा पूर्वं वस्तु एव ज्ञातव्यमस्ति। तत्र उत्पत्तिविधिः तादृशो भवति यत्र कर्मस्वरूपं बोध्यते, कर्मस्वरूपबोधनमेव तस्य विधेः कार्यम्। विनियोगविधिः यः अस्ति तस्य कार्यं तु पूर्वं ज्ञातस्य कर्मस्वरूपस्य किम् अङ्गम्, अङ्गविशेषसम्बन्धबोधनम्। अधिकारविधेः प्रयोजनमस्ति ज्ञातस्य कर्मणः फलविशेषसम्बन्धबोधनम्। प्रयोगविधेः कार्यं वर्तते समस्त अंग सहितस्य तस्य कर्मणः येन क्रमेण अनुष्ठानं कर्तव्यम्, एतद् बोधनमस्ति। एवं चत्वारः विधिप्रकाराः। तत्र उत्पत्तिविधिः कर्मस्वरूपमात्रबोधको विधिः। अत्र एवं न अस्माभिः ज्ञातव्यं, कर्मस्वरूपापेक्षया अधिकं यत्र बोध्यते सः उत्पत्तिविधिर्नेति न मन्तव्यम्। तत्र कर्मस्वरूपं बोध्यते, अधिकं च बोध्यते, तथापि कर्मस्वरूपं बोध्यते। प्रप्रथमं कर्मस्वरूपं यस्मिन् विधिवाक्ये बोध्यते तद्विधिवाक्यं तस्य कर्मणः उत्पत्तिविधिः, उत्पत्तिविधिवाक्यम् इति ज्ञातव्यम्। तत्र अन्यत् बोध्यते वा न वा चिन्ता नास्ति। कर्मणः स्वरूपं नाम किम् इति, अनन्तरम् अङ्गं नाम किं, प्रधानं नाम किं? कथयामि। क्रमेण अस्य यदा उदाहरणम् आगमिष्यति तदा ज्ञातुं शक्यते। इदानीं अग्निहोत्रं जुहोति इति वाक्यम् उदाहरणत्वेन दत्तमस्ति। इदम् उत्पत्तिविधिः इति उच्यते। कथम्? अनेन वाक्येन किं विधीयते? अग्निहोत्र संज्ञकः होमः विधीयते।
हु धातुना यः अर्थः उक्तः सः एव तस्य होमस्य स्वरूपम्। अस्तु, होमः जातः, कश्चन होमः अत्र विधीयते इति, तस्य होमस्य द्रव्यं किम् इति पुनः आकाङ्क्षा भवति। तदानीं द्रव्यबोधकं वाक्यम् आयाति दध्ना जुहोति। अत्र किं क्रियते? पूर्ववाक्यविहितं होमम् उद्देश्य कोटौ निवेश्य तदङ्गतया द्रव्यं बोध्यते। नाम दधि रूपं द्रव्यम् अस्य अग्निहोत्रस्य अङ्गम्, अङ्गम् इति उच्यते। अङ्गम् इति पारिभाषिकं पदम्, नाम अङ्गाङ्गिभावः इति उच्यते। एवञ्च दधना द्रव्येण अग्निहोत्रं कुर्यात् इति। तस्यैव अग्निहोत्रस्य फलबोधकं वाक्यं वर्तते, अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्यम्। अनेन वाक्येन अग्निहोत्रस्य किं फलम् इत्येतत् प्रतिपाद्यते। तत् उत्पत्तिवाक्ये अग्निहोत्र होमेन किंचित् इष्टं साधनीयम् इति अवगतं। तद् इष्टं किम् इत्येतत् अधिकारविधिना अस्माभिः विशेषतः ज्ञायते। तत्र अग्निहोत्र होमेन किमपि इष्टं यद् भावनीयमस्ति तद् इष्टं किम् इत्यपेक्षायां स्वर्गरूपम् इष्टं भावयेत् इति अनेन विधिना बोध्यते। यदा इदम् इष्टं स्वर्गरूपम् इति ज्ञायते तदा यः स्वर्गं कामयते सः स्वर्गकामः अस्मिन् अग्निहोत्रे अधिकारी इति ज्ञातुं शक्यते। अयम् अधिकारविधिः इति उच्यते। फलस्वाम्यबोधको विधिः इति तस्य लक्ष्यम्। फलं कस्य भवति? यः फलकामः सन् अधिकारी सन् इदं कार्यं करोति तस्य एतत् कर्मजन्यं फलं भवति। प्रयोगविधि इत्यत्र यावन्ति अङ्गानि इदानीं दध्ना जुहोति इति उक्तम्। होमः कर्तव्यः इत्युक्ते केन होमः कर्तव्यः इति यावत्पर्यन्तं नोच्यते किं होमः कर्तुं शक्यते? न शक्यते। अतः केन द्रव्येण इति अवश्यं वक्तव्यम्। अपेक्षितांशः अयं सर्वोऽपि भवति, अन्यथा न कर्तुं शक्यते। अतः अपेक्षितांशद्वयम् अत्र यागस्य रूपशब्देन उच्यते, स्वरूपशब्देन न। यागस्य च द्वे रूपे, द्रव्यं देवता च, याग इति उपलक्षणम्। होमस्यापि द्वे रूपे। रूपशब्दस्य कोऽर्थः? रूप्यते अनेनेति रूपम्। होमः कर्तव्यः इत्युक्ते कस्यै देवतायै केन द्रव्येण इत्येतत् न ज्ञायते चेत् तदा होमः कर्तुं न शक्यते। तस्मात् अवगतं होमम् एतद् द्रव्यं देवता इत्येतद्द्वयम् अनुष्ठानयोग्यं सम्पादयति। अतः रूपयति इति कृत्वा द्रव्यं देवता एतद्द्वयं तस्य रूपम् इति उच्यते। स्वरूपम् इति स्वस्य रूपं। स्वरूपम् इत्यर्थे अयं रूपशब्दः नास्ति इति ज्ञातव्यम्। पुनश्च एतदपेक्षया पूर्वाङ्गानि उत्तराङ्गानि इति बहूनि अङ्गानि भवन्ति। सन्निपत्योपकारकाणि अङ्गानि, अदृष्टद्वारा उपकारकाणि, आराधोपकारकाणि अङ्गानि, एतानि सर्वाणि अङ्गानि मिलित्वा पूर्वोत्तर अङ्गकलापविशिष्टस्य प्रधानस्य कर्मणः क्रमेण एकः प्रयोगः भवति। सः प्रयोगविधिः इति उच्यते। प्रयोगविधिः इति कश्चित् नूतनः प्रयोगविधिः नास्ति, परन्तु सर्वेषां विधिवाक्यानां नाम अङ्गविधिवाक्यानां प्रधानविधिना सह एकवाक्यता अस्ति। यदा एकवाक्यता सम्पाद्यते तदा समग्रं मिलित्वा एकः विधिः सम्पद्यते। अङ्गवाक्य एकवाक्यतापन्नः प्रधानविधिः, सः प्रयोगविधिः। तेन समग्र अङ्गकलापोपेतस्य प्रधानस्य कर्मणः अनुष्ठानं कथम् इति बोध्यते। तेन क्रमेण कथं कर्तव्यम् इति। एवं सामान्यतः चतुर्विधा विधेः प्रकारचतुष्टयं निरूपितम्। अग्रे गच्छामः। इतः परं विचारः अस्ति, विधिवाक्यं यदा स्वीक्रियते तत्र विधिवाक्ये अवश्यं
एकं क्रियापदम् अस्ति। तत्र क्रियापदे यः प्रत्ययभागः वर्तते स एव प्रवर्तना शाब्दीभावना इति उच्यमानं विधिम् अभिधत्ते, तस्यार्थः भवति। तर्हि धात्वर्थस्य तस्मिन् स्थले भावनायां यः अन्वयः अस्ति, नाम विधेयभावनायाम् अन्वयः, सः केन रूपेण इति ज्ञायते। अयं विचारः करणीयः अस्ति। विधेयभावना इति आर्थी भावना मया उक्ता। विधिरूपा एका भावना, लिङ् प्रत्ययार्थः, लिङ् लेट् लोट् तव्य प्रत्ययार्थः, तया भावनया विधेय अपरा भावना प्रवृत्ति रूपा भावना, सा भावना आर्थी भावना इति उच्यते। तस्यां भावनायां प्रवृत्ति रूपायां धात्वर्थः अन्वयं प्राप्नोति। केन रूपेण अन्वयं प्राप्नोति? यतः भावनायाः अंशत्रयं वर्तते। किं भावयेत्, केन भावयेत्, कथं भावयेत् इति अंशत्रयं। तत्र कुत्र अन्वेति इत्युक्ते क्वचित् धात्वर्थः करणत्वेन अन्वेति, क्वचित् धात्वर्थः कर्मत्वेन अन्वेति, क्वचित् एतद्द्वयमपि नास्ति पृथक् आश्रयत्वेन अन्वेति इति अन्वयप्रकारत्रयं विधिवाक्ये उपलभ्यते। अस्माभिः लौकिकम् उदाहरणमपि अत्र द्रष्टुं शक्यं। देवदत्तः पचति इति यदा प्रयोगः क्रियते तदा पचति इत्यस्य स्थाने विवरणवाक्यम् उच्यतां। पचति इत्यस्य किं विवरणं? पाकं करोति, पाकं करोति इत्येवं पचति इत्यस्य विवरणं क्रियते। मीमांसकमतानुसारेण पाकं करोति इति पदद्वयं पचति इति एकस्य पदस्य विवरणं। तर्हि तत्र विव्रियमाणं यत् पदमस्ति तत्र भागद्वयं कल्पयित्वा धातुभागस्य पाकम् इत्यनेन विवरणं, प्रत्ययभागस्य करोति इत्यनेन विवरणम्, एवं विभागः वर्तते। तेन विवरणेन अस्माकं शक्तिग्रहो जायते। तत्र किं वर्तते? आख्यातस्य करोति पदवाच्य कृतौ शक्तिः, एवं धातोः पाके शक्तिः। पाकम् इति कर्मत्वं यदस्ति तत्तु अन्वयबलात् लभ्यते। धात्वर्थः तस्यां कृतौ कर्मत्वसम्बन्धेन अन्वेति। तर्हि पाकं करोति इति विवरणं सङ्गच्छते, धात्वर्थस्य कर्मत्वं लभ्यते। एवञ्च सामान्यतः लोके प्रसिद्धं पचति इत्यस्य कोऽर्थः पाकं करोति, एवं विवरणं कुर्वन्ति। अस्तु, अत्रैव अहं प्रकारान्तरं प्रदर्शयामि। देवदत्तः ओदनं पचति, एवं क्रियते प्रयोगः। ओदनं पचति इत्युक्ते कथं विवरणं कर्तव्यम्? ओदनम् इति तथैव अस्ति, पाकं पचति इत्यस्य स्थाने पदान्तरं प्रक्षिप्यताम् इत्युक्ते तदा पाकेन करोति इति विवरणम्। इदं लोके अत्यन्तं प्रसिद्धं नास्ति। देवदत्तः पाकेन ओदनं करोति। पूर्वं पचति इत्यस्य पाकं करोति इति विवरणमासीत्। इदानीम् अस्मिन् वाक्ये पाकेन करोति इति विवरणमस्ति। तेन किं ज्ञायते? अस्मिन् वाक्ये यदा करोति इत्यस्य उद्देश्यम् ओदनः इति कर्मकारकम् अन्यत् लब्धं, तदा पुनः धात्वर्थः कर्मकारकत्वेन न अन्वेति, किन्तु करणकारकत्वेन अन्वेति। यथा करणाकाङ्क्षा वर्तते, तथा च पाकेन करोति इति तत्र अन्वयः भवति। एतत् दृष्टान्तद्वयं परिशील्यते चेत् अस्माकं किं लभ्यते? धात्वर्थः आख्यातार्थभावनायां द्वेधा अन्वेति। कर्मत्वेन कुत्रचित् अन्वेति, कुत्रचित् करणत्वेन अन्वेति। इदानीम् अत्र पश्यामः। करणत्वेन इत्यस्य उदाहरणं दत्तम्, अग्निहोत्रं जुहोति। इदं वाक्यम् अग्निहोत्रं जुहुयात् इति रूपेण परिणामं कृत्वा स्वीक्रियताम्। यतः अत्र विधिवाक्यं स्वीकर्तव्यमस्ति। विधिवाक्ये इदानीं हू धातुः अस्ति, ततः परं प्रत्ययभागेन आर्थी भावना, पुनश्च प्रवर्तनात्मिका शाब्दी भावना, एतद्वयमपि उपस्थाप्यते। तत्र
प्रवर्तनारूप विधिभावनायाः विषयीभूता या आर्थीभावना तस्याम् आर्थीभावनायां किम् इति कर्माकाङ्क्षा वर्तते। किं भावयेत्? एकः नियमः अस्ति, षष्ठाध्यायस्य प्रथमपादे प्रथमाधिकरणे निर्णीतमस्ति, विधिवाक्ये आख्यातार्थभावनायां यत् पुरुषेण अभीष्टं तदेव कर्मत्वेन अन्वेति इति नियमः। अयं स्वर्गकामाधिकरणन्यायः इति उच्यते। विधिवाक्यस्थले इत्युक्ते सामान्यवाक्यस्थले अपेक्षा नास्ति। पचति इत्युक्ते पाकं करोति इति वर्णयितुं शक्यते, परन्तु पचेत् इत्येवं विधिवाक्यं क्रियते चेत् तदानीं पाकं करोति न, अन्यत् किञ्चित् पुरुषस्य यत् इष्टं वर्तते तद् इष्टमेव तत्र साध्यत्वेन अन्वेति। धात्वर्थः अत्र यः वर्तते होमः, सः पुरुषस्य इष्टो भवति वा तद् द्रष्टव्यम्। इष्टः स्वयं न भविष्यति, इदानीम् इष्टः न भवितुमर्हति। यतः प्रप्रथमम् अस्मिन् वाक्ये अयं होमः इदानीं ज्ञायते, पूर्वम् अयं होमः ज्ञातः नासीत्। यत् ज्ञातं सत् स्वतः इष्यते। किम् इष्यते इत्युक्ते सुखं चेत् स्वयम् इष्यते। इदं सुखम् इति ज्ञातं चेत् तदानीं तत् इष्टं, परन्तु होमः सुखात्मको वर्तते वा न वर्तते, अतः स्वतः इष्टं नास्ति। एवञ्च स्वतः इष्टं भवति सुखं, दुःखाभावश्च इत्यपि वक्तुं शक्यते। दुःखाभावोऽपि स्वतः इष्टः, अन्यत् सर्वं तत् साधनत्वेन इष्टम्। अनेन मम इष्टं सिद्ध्यति इति ज्ञातं चेत् येन सिद्ध्यति तस्मिन् साधनेऽपि मम इच्छा जायते, तत् साधनमपि मम इष्टं जायते। एवञ्च होमस्य इष्टत्वं तदा भवेत् यदा होमेन मम किञ्चित् इष्टं सिद्ध्यति इति ज्ञातं भवति। होमः मम इष्टसाधनम् इति ज्ञातं चेत् ततः परं होमोऽपि इष्टं भविष्यति। परन्तु प्राथमिकवाक्ये होमस्य इष्टसाधनत्वं न अवगतमस्ति इति कृत्वा तस्य इष्टत्वं न वक्तुं शक्यते। तस्मात् तादृशभावनायां साध्याकाङ्क्षायां यत्किञ्चिदिष्टम् इति अध्याहर्तव्यं। सामान्यतः विधिस्थले अवश्यम् इष्टं भवति, तत् इष्टं किं भवति इति तु पश्चात् अधिकारविधिना ज्ञायते। तथा च इष्टं भावयेत्, केन इति अपेक्षा वर्तते, तदिष्टं केन भावयेत्, तदा अयं धात्वर्थः करणत्वेन अस्मिन् वाक्ये अन्वेति। अग्निहोत्र होमेन इष्टं भावयेत्। इदानीम् अनेन वाक्येन होमस्य यत्किञ्चित् इष्टसाधनत्वं ज्ञातम्। अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्येन च तद् इष्टं स्वर्गरूपम् इति विशेषः अवगतः। इतः परम् अयम् अग्निहोत्रहोमः अपि मम इष्टः जातः। यथा स्वर्गसाधनत्वं जातम्, इष्टसाधनत्वं जातम्। इदानीम् अग्रिमं वाक्यं दध्ना जुहोति इति वाक्यम्। तस्मिन् वाक्ये एवमेव दध्ना जुहुयात् इत्यत्र भावनायां किं भावेत् इति आकाङ्क्षायां होमः इदानीं साध्यत्वेन अन्वेति। होमः इदानीम् इष्टः इति कृत्वा हुधातुना उच्यमानः होमः साध्यत्वेन अन्वेति। होमं भावयेत् केन इत्यपेक्षायां दध्ना, दधिद्रव्यं तत्र करणत्वेन अन्वेति। तथा च दध्ना होमं भावयेत्। एतच्च किमर्थम् उच्यते, उभयत्रापि जुहुयति जुहोति इत्येव अस्ति, जुहुयात् इत्येव अस्ति, परन्तु एकस्मिन् वाक्ये जुहोति इत्यस्य होमेन भावयेत् इति उच्यते अर्थः, अन्यस्मिन् वाक्ये होमं भावयेत् इति उच्यते। तत् कथम् इत्युक्ते तत्र नियामकः न्यायः एवं वर्तते। इतः परम् आश्रयत्वेन अन्वयस्य एकम् उदाहरणं दत्तं। तत्र होमः अस्यां भावनायां साध्यम् अपि न भवति, साधनम् अपि न भवति, किन्तु दूरे स्थित्वा उपकारं करोति। तत् कथं, तस्य आश्रयः इति नाम क्रियते। कथं, दध्ना इन्द्रियकामस्य जुहुयात् इति वाक्यमस्ति। अस्मिन् वाक्ये इन्द्रियकामस्य इति पदेन इन्द्रियं फलम् उपस्थापितम्। दध्ना इति तृतीयान्तं वर्तते, तेन करणम् उपस्थापितम्। तर्हि किं जातम्,
दध्ना इन्द्रियं भावयेत्। भूधातुना होमः एकः अस्ति। अयं होमः अग्निहोत्रहोमः एव, प्रकृतः होमः। अयं होमः कुत्र अन्वेति? न साध्यं साध्यत्वेन अन्वेति, न साध्यत्वेन अन्वेति, नापि करणत्वेन अन्वेति। तर्हि कस्य तस्य कुत्र अन्वयः अस्ति, कथम् अन्वयः अस्ति? एवम् अन्वयः अस्ति। अत्र दध्नः आकाङ्क्षा वर्तते। दध्ना इन्द्रियं भावयेत्। इन्द्रियरूपफलं प्रति दधि द्रव्यं साधनम् इत्येतावद् अवगतम्। परन्तु दध्ना किमपि कर्तव्यं, तदा एव तत् साधनं भवेत्। तूष्णीं दधि कुत्रचित् स्थापितम् अस्ति चेत् तेन इन्द्रियं भविष्यति वा? तस्य उपयोगः करणीयः कुत्रचित्। तर्हि कुत्र उपयोगः भवेत्? कस्याञ्चित् क्रियायां दध्नः उपयोगः क्रियते चेत् तेन दध्ना अस्माकं फलं भवति। तर्हि का क्रिया भवतु? भक्षणक्रिया भवतु वा इत्युक्ते न, भक्षणक्रिया न। तत्र का क्रिया इति विशिष्य वक्तव्यमस्ति। तदा अयं यः प्रकरणेन प्राप्तः अग्निहोत्रहोमः सः तत्र उपकारं करोति। अग्निहोत्रहोमं यदि दध्ना करोति, नाम अग्निहोत्रहोमस्य यदा साधनं भवति दधि, तदा तद् दधि इन्द्रियरूपं फलं सम्पादयति। समीचीनं? तर्हि अग्निहोत्रहोमस्य साधनीभूतेन दध्ना इन्द्रियं भावये, इन्द्रियरूपं फलं भावये इति वाक्यार्थः भवति। एवञ्च दध्नः इन्द्रियरूपफलं प्रति यत् करणत्वं, तादृशकरणत्वसम्पादकक्रिया भवति अत्र होमः इति कृत्वा होमस्य अत्र आश्रयत्वम् इति उच्यते। आश्रयशब्दः पारिभाषिकः। होमम् आश्रित्य दधि इन्द्रियरूपं फलं सम्पादयति। लौकिकम् एकम् उदाहरणम् अहं वदामि। भेषजकामः न, भेषजकामः न, आरोग्यकामः, रोगनिवृत्तिकामः, आरोग्यकामः अनेन औषधेन आरोग्यं भावयेत्। समीचीनं? किञ्चित् औषधम् अस्ति। इदं कस्य औषधं? कस्य रोगस्य कृते? रोगस्य कृते इत्युक्ते रोगस्य निवृत्तेः कृते इति स्वीकर्तव्यं। कस्य रोगस्य निवृत्तये इदम् औषधं? किञ्चित् वदति आरोग्यार्थम् इति। एवञ्च एतद् रोगनिवृत्त्यर्थम् इदम् औषधम्। अस्तु, तद् औषधम् अस्ति। तावता रोगनिवृत्तिर्भवति वा? न भवति। तस्य सेवनं कर्तव्यमस्ति। भक्षणं वा, यत् सेवनप्रकाराः अनेकविधाः भवेयुः। तत्र भक्षणेन औषधम् अस्माकम् आरोग्यं सम्पादयति, रोगनिवृत्तिं सम्पादयति। इदानीं तस्य औषधस्य भक्षणं रोगनिवृत्तिं प्रति कारणं वा, अथवा भक्षणम् आश्रित्य तद् औषधं रोगनिवृत्तिं प्रति कारणं वा? चिन्तनीयं किल? इदानीम् अस्माकं सन्देहः भवेत्। दध्ना अग्निहोत्रहोमः क्रियते चेत् इन्द्रियरूपं फलं यत् आगच्छति, तत् फलं दध्नः फलं वा, होमस्य फलं वा? कथं ज्ञातव्यम्? एवञ्च औषधपानस्य इदं फलं वा, पीतस्य औषधस्य तत् फलं वा इत्युक्ते मीमांसाशास्त्रं तत्र विवेचनं कुर्यात्। पानं यदस्ति तत् सामान्यतः क्रिया। सा क्रिया औषधपानं वा भवतु, अन्यत् जलपानं वा, पयःपानं वा, सर्वत्र समाना। एवञ्च सा क्रिया अत्र औषधनिवृत्तिरूपम् असाधारणं फलं न जनयति, किन्तु औषधमेव तत् जनयति, तादृशं फलं। परन्तु केवलम् औषधं न जनयति, पानक्रियाम् आश्रित्य तद् औषधम् आरोग्यं, रोगनिवृत्तिरूपं फलं जनयति। औषधम् असाधारणकारणम्। एवञ्च रोगनिवृत्तिं प्रति औषधं साधनं। तद् औषधं पानक्रियाम् आश्रित्य इदं फलं सम्पादयति। एवञ्च एतादृशं स्थलमपि तत्र वर्तते। तथा तद् आश्रयत्वेन धात्वर्थस्य सम्बन्धः इति उच्यते। आरोग्यकामः औषधं सेवेत इति किञ्चिदस्ति चेत् तदानीम् औषधम् इति द्वितीया करणत्वेन करणीया, आरोग्यम् इति कर्मकारकम् औषधेन
सेवनाश्रितेन भक्षणादि आश्रितेन किं भावेत् आरोग्यं भावेत् इति वाक्यार्थवर्णनं क्रियते। अग्रे गच्छामः। विधिवाक्यार्थस्य निरूपणावसरे बहवः स्वल्पाः नियमाः विषकलिताः नियमाः अनेके सन्ति। तत्र एकः अयमपि नियमः स्वीकर्तव्यः अस्ति। वाक्यार्थविधिः अन्याय्यः श्रुत्यर्थविधिसम्भवे। अत्र श्रुत्यर्थः वाक्यार्थः इति पदद्वयं पारिभाषिकम्। अस्माकम् अयं श्रुत्यर्थ श्रुतेः अर्थः श्रुत्यर्थः इति अर्थः न। वाक्यस्य अर्थः वाक्यार्थः वाक्यार्थबोधः इति उच्यते खलु, सः वाक्यार्थः अत्र न। एकस्मिन् वाक्ये विधिबोधकं यत् पदमस्ति तत् एकं पदं स्वीक्रियताम्। यथा जुहुयात् इति पदं स्वीकृतम्। अत्र इदम् एकं पदम् अस्मिन्नेव पदे विभागं कृत्वा भागद्वयं कृत्वा धात्वर्थः समानपदोपात्तः अर्थः विधेयः विधेयः उच्यते चेत् सः श्रुत्यर्थः इति उच्यते। समानपदोपात्तः अर्थः श्रुत्यर्थः। समानपदोपात् केन समानपदोपात्तः? विधिना। यस्मिन् पदे विधिरस्ति तेनैव पदेन यदि विधेयं समर्प्यते तर्हि सः विधेयः श्रुत्यर्थः इति उच्यते। इदं पारिभाषिकं पदम्। सति सम्भवे श्रुत्यर्थविधानं न्याय्यम्। नाम विधिना नाम जुहुयात् इत्यनेन सति सम्भवे हुधात्वर्थः होमः विधातव्यः, सः न्याय्यः। सः पूर्वमेव विहितः, अतः विधातुं न शक्यते। तदा किं क्रियते? तदा तद् उद्देश्यकोटौ स्थापयित्वा अन्यत् विधीयते। तदुच्यते वाक्यार्थः इति। पदान्तरेण उपात्तः यः अर्थः सः विधेर्विधेयो भवति चेत् तद्भवति वाक्यार्थविधानम्। पारिभाषिकं पदम्। सति सम्भवे श्रुत्यर्थविधानं स्वीकार्यम्, अन्य तद् नास्ति न सम्भवति चेत् तदानीं वाक्यार्थविधानम् इष्यते। यथा दध्ना जुहोति इत्यत्र अग्निहोत्रं जुहोति इत्यत्र श्रुत्यर्थविधानं। यथा होमो विधीयते, होमस्तु जुहुयात् इति एकेन पदेन विधिबोधकपदेनैव उपात्तः वर्तते। परन्तु दध्ना जुहुयात् इत्यत्र विधेयं दधि वर्तते, तत् भिन्नपदेन उपात्तं वर्तते। तस्मात् तत्र वाक्यार्थविधानम्। अयं कथं दोषः इत्युक्ते सति सम्भवे परिहरणीयो दोषः। सर्वथा परिहरणीयः इति नास्ति। सोमेन यजेत इत्यत्र विशिष्टविधिस्वीकारे सोमविशिष्टयागो विधीयते। तदा कः विधीयते? यागः खलु। सः समानपदेन उपात्तः अस्ति यजेत इति पदेन, सः भवति श्रुत्यर्थः। इदानीं श्रुत्यर्थविधिर्भवति। यदि इदं वाक्यं पूर्वपक्षयुक्तरीत्या यागम् उद्दिश्य सोमरूपं द्रव्यं विधत्ते तदा वाक्यार्थविधिः भवति। तद् न न्याय्यम्। वाक्यार्थविधिरन्याय्यः श्रुत्यर्थविधिसम्भवे। अयमेकः विषयः अस्ति। ततः परं सामान्यतः सर्वत्रापि विधिवाक्यार्थः अप्राप्तः भवति इति नियमः अस्ति। अयं तु मया पुनः पुनः उच्यते। किमर्थम् इत्युक्ते अप्राप्तार्थ एव विधेयः। प्राप्तार्थः सर्वोऽपि अनुवादकोटो आगच्छति। अतः अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्यमस्ति। अग्निहोत्रं जुहुयात् इति पृथग् वाक्यम्। अग्निहोत्रं जुहुयात् इति उत्पत्तिविधिः, अग्निहोत्रं जुहुयात् स्वर्गकामः इति अधिकारविधिः। तत्र कः विशेषः अस्ति? अग्निहोत्रं जुहुयात् इत्यत्र होमो विहितः, तस्य होमस्य अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यत्र विधानं नाम किं? पुनर्विधानं कथं स्यात् इत्युक्ते अत्र एकः विषयः वक्तव्यः अस्ति। अज्ञातांशबोधनं तु अत्र वर्तते फलसम्बन्धांशे। तस्य होमस्य स्वर्गरूपफलसम्बन्धः पूर्वं न ज्ञातः, अनेन ज्ञाप्यते। तर्हि अत्र कथं वाक्ये अन्वयः भवति? अग्निहोत्रहोमेन स्वर्गं भावेत्। यथा उत्पत्तिवाक्ये अन्वयः तथैव अत्रापि अन्वयः। एकः अंशः अस्माभिः अत्र अवश्यं ध्यातव्यः वर्तते।
एकस्य एकवारं विधेयता इति उक्तं किल। एकवारमेव सः अज्ञातो भवति, परन्तु मीमांसा शास्त्रे एकस्य त्रिवारं विधिविषयता भवितुमर्हति। एकस्य त्रिः विधिविषयता अर्थः अर्थः विधीयते, परन्तु एकस्य विधेयता त्रिविधा विधेयता संभवति। कथम्? अज्ञात स्वस्वरूप अवगम विषयता इयमेका विधेयता। यदा उत्पत्तिवाक्यं स्वीकुर्मः तदा अज्ञातं तत् स्वरूपम् अवगम्यते, अन्यथा अयं होमः इत्येव न ज्ञातः अस्ति। तर्हि तादृशम् अज्ञातस्वरूप बोधयति एकं वाक्यम्, इयमेका विधेयता। पुनश्च तस्यैव ज्ञातस्य स्वरूपस्य फलोद्देशेन विधेयता संभवति। इदं भवति इष्टसाधनत्वबोधनम् अत्र नूतनम्। पूर्वं तु स्वरूपम् अवगतं, द्वितीयेन विधिना तत्र स्वर्गरूप इष्टसाधनत्वं बोध्यते। तर्हि इदानीं पुनरपि अज्ञातांशः बोध्यते खलु। अत्रापि इष्टसाधनत्वबोधनार्थं तस्य विधेयता अङ्गीक्रियते। फलस्य विधेयता नास्ति, फलोद्देशेन यागस्यैव विधेयता, होमधात्वर्थस्यैव विधेयता। एवञ्च अग्निहोत्रहोमस्य अग्निहोत्रं जुहुयात् इति उत्पत्तिवाक्ये एकवारं स्वरूपबोधनार्थं विधिरस्ति। पुनश्च अग्निहोत्रं जुहुयात् स्वर्गकामः इति अधिकारवाक्ये स्वर्गसाधनत्वेन रूपेण स एव अग्निहोत्रहोमः पुनर्विधीयते। तृतीयवारं पुनर्विधानं कुत्र? प्रयोगविधौ। सकलाङ्गोपेतस्य अग्निहोत्रस्य पुनर्विधानं भवति प्रयोगविधि। तेन कृतिसाध्यत्वम् अवगम्यते। प्रवृत्तिं प्रति स्वरूपं ज्ञातव्यं, तत्र इष्टसाधनत्वज्ञानम् अपेक्षते, कृतिसाध्यत्वज्ञानम् अपेक्षते। एतत्त्रयम् अस्ति चेदेव कश्चित् अग्निहोत्रं कर्तुं प्रभवति। तथा च प्रवृत्तिं प्रति यस्मात् इष्टसाधनताज्ञानं कृतिसाध्यताज्ञानम् एतद्वयमपि अपेक्षते, तदा प्रवर्तनया प्रवृत्तिः सम्पादनीया खलु। तां प्रवृत्तिं सम्पादयितुं सा प्रवर्तना तस्य इष्टसाधनत्वेन एकवारं विधिम् अनुमन्यते, कृतिसाध्यत्वेन च एकवारं विधिम् अनुमन्यते। एवञ्च स्वरूपबोधनम् एकेन विधिना क्रियते, तस्य इष्टसाधनत्वबोधनम् अपरेण विधिना, कृतिसाध्यताबोधनम् अपरेण विधिना। एवं त्रिविध विधि विधेयता एकस्य होमस्य भवति, तदा एव प्रवृत्तिः सम्भवति। तथा च अग्निहोत्र होमः त्रिषु वाक्येषु विधीयते। उत्पत्तिवाक्ये विधीयते, अधिकारवाक्यं यदस्ति तस्य विनियोगवाक्यं। कस्य विनियोगवाक्यम्? अग्निहोत्र होमस्य फलोद्देशेन विनियोगवाक्यम्। एवञ्च फलसाधनत्वेन विधीयते, पुनश्च प्रयोगविधिना एकवारं विधीयते। एवं त्रिविधा विधेयता भवति। अयमपि अंशः स्मर्तव्यः अस्ति, यतः अग्रे इति न सामान्यतः उपयुज्यते शास्त्रे अयं विषयः। अग्रे गच्छामः। इतः परं शास्त्रे तत्र कर्मविधिः, गुणविधिः, विशिष्टविधिः, फलाय गुणविधिः इत्येवं सर्वं नाम क्रियते खलु। एते सर्वे विधेः प्रभेदाः इति न मन्तव्यम्। पूर्वं त्रिविधः विधिः इति उक्तम्, अनन्तरं चतुर्विधः विधिः इति उक्तम्। ततः परम् एवं रीत्या कर्मविधिः, गुणविधिः, दधिविधिः, पयोविधिः एवं रीत्या प्रकारः नास्ति। अयं न विभागः, किन्तु विधेयांशः कः इति निर्धार्य तद्विधित्वेन तद्वाक्यं व्यवह्रियते। यथा अग्निहोत्रं जुहोति, अत्र किं विधीयते? अग्निहोत्राख्यं कर्म विधीयते, होमो विधीयते, कर्मविधिः। भवद्भिः इदानीम् अयम् उत्पत्तिविधिर्वा इत्युक्ते उत्पत्तिविधिः एव भविष्यति। अयमेकः अन्यः प्रकारः कर्मविधिः इति न चिन्तनीयम्। एवं दध्ना जुहोति इत्यत्र किं विधीयते? दधि विधीयते होमोद्देशेन। तर्हि अयं कः विधिः? गुणविधिः इति उच्यते। गुणविधिः इति एकः प्रकारः नास्ति, अयं विनियोगविधौ अन्तर्भवति। यथा दधिद्रव्यस्य विनियोगविधिः अङ्गाङ्गिभावबोधकः विधिः, सम्बन्धबोधकः अङ्गाङ्गिसम्बन्धबोधको विधिः इति उक्तम्। अत्र होमः प्रधानं, दधि तस्य साधनत्वेन अङ्गम्। एतद् बोधयति
दध्ना जुहोति इति वाक्यं। तथा च इदं गुणविधिः इति उच्यते खलु। गुणविधिः इत्युक्ते विनियोगविधौ अन्तर्भवति। सोमेन यजेत इदं विशिष्टविधिः इति उच्यते। अत्र सोमद्रव्यविशिष्ट यागः इष्टोद्देशेन विधीयते इति। अत्र अयं कः विधिः इत्युक्ते अयम् उत्पत्तिविधिः। अयम् उत्पत्तिविधौ अन्तर्भवति। एवञ्च सोमेन यजेत इत्ययं विशिष्टं विधेयं खलु। विशिष्टयागः अतः विशिष्टविधिः। एवञ्च विशिष्टविधिः इति कश्चित् पृथक् प्रकारः नास्ति। फलाय गुणविधिः इति उच्यते। दध्ना इन्द्रियकामस्य जुहुयात्। तस्य विवरणं मया कृतम्। इन्द्रियरूपफलोद्देशेन दधिरूपं द्रव्यम् अग्निहोत्रहोमम् आश्रित्य विधीयते। अग्निहोत्रहोमाश्रितं द्रव्यं विधीयते। अयं कः विधिः? नूतनविधिः इति नास्ति, अयं विनियोगविधिरेव। यथा फलोद्देशेन दध्नः विधायकः अयं विधिः इति। एवं रीत्या सामान्यतः मीमांसाशास्त्रे विधिविषये यद् ज्ञातव्यमस्ति तत्सर्वं ज्ञातम्। इतः परं वयं तात्पर्यलिङ्गानां विषये किञ्चित् अवलोकनं कुर्मः। षड्विधानि तात्पर्यलिङ्गानि। उपक्रमोपसंहारौ अभ्यासः, अपूर्वता, फलम्, अर्थवादः, उपपत्तिः इति तात्पर्यनिर्णये लिङ्गषट्कं प्रदर्शितमस्ति। षट् तात्पर्यलिङ्गानि इति उच्यते। उपक्रमोपसंहारौ इति मिलित्वा एकं तात्पर्यलिङ्गम्। अभ्यासः इति द्वितीयम्, अपूर्वता इति तृतीयं, फलं चतुर्थम्, अर्थवादः इति पञ्चमम्, उपपत्तिः षष्ठम्। एवं षट् तात्पर्यलिङ्गानि। अस्तु, एतैः लिङ्गैः किं ज्ञायते? तात्पर्यं ज्ञायते। लिङ्गं नाम ज्ञापकम्। एतानि लिङ्गानि तात्पर्यं बोधयन्ति। कस्य तात्पर्यं बोधयन्ति? एकैकस्य विधिवाक्यस्य अथवा एकैकस्य वाक्यस्य इति न। इतः प्राक् अस्माभिः ये न्यायाः दृष्टाः तत्र वाक्यात् जायमानबोधः कीदृशो भवति? मम वाक्यस्य तात्पर्यं कथं ज्ञातव्यम् इति अयमेव अंशः पूर्वं गृहीतः अस्ति। इदानीम् एतेषां लिङ्गानाम् उपयोगः तत्र नास्ति। अग्निहोत्रं जुहुयात् स्वर्गकामः अस्य वाक्यस्य कुत्र तात्पर्यम् इति निर्णेतुम् एतेषां लिङ्गानाम् उपयोगः न। अतएव मया पृच्छ्यते कस्य तात्पर्यलिङ्गानि, कस्य तात्पर्यस्य ज्ञापकानि एतानि लिङ्गानि? न एकस्य वाक्यस्य नापि एकस्य पदस्य, किन्तु यत्र वाक्यानां समूहो वर्तते, परस्पर वाक्यैकवाक्यतापन्नः वाक्यसमूहो वर्तते, तस्मिन् वाक्यसमूहे प्राधान्येन प्रतिपाद्यं किम्? कस्य प्रतिपाद्यविषयस्य प्राधान्यम् इति निर्णेतुम् एतेषां लिङ्गानाम् उपयोगः। अत्र तात्पर्यशब्देन शाब्दबोधे उच्यते खलु, वक्तुः इच्छा विवक्षितोऽर्थः तात्पर्यविषयः इति। वक्तुमिच्छा विवक्षा विवक्षैव तात्पर्यं, तथा न। एकैकेन वाक्येन शाब्दबोधजन्यार्थं किञ्चित् तात्पर्यज्ञानम् अपेक्षते। तत्र पदस्य तात्पर्यज्ञानं कुत्रचित् अपेक्षते, कुत्रचित् वाक्यार्थे कस्मिन् वाक्यार्थे तात्पर्यज्ञानम् इत्यपि अपेक्षते। तत्र अस्य उपयोगः नास्ति। सैन्धवम् आनय इति वाक्यं प्रयुक्तम्। सैन्धवशब्दस्य अर्थद्वयम् अस्ति। तत्र लवणम् इत्यपि अर्थः भवति, अश्वः इत्यपि अर्थः भवति। परन्तु अत्र किं विवक्षितमस्ति अनेन इति ज्ञातव्यम्। तदर्थं प्रकरणम् आलोचनीयं। कस्मिन् प्रकरणे कस्मिन् सन्दर्भे अयम् इदं वाक्यम् उच्चारयति इति। तदा प्रकरणादिकं तात्पर्यग्राहकम् उच्यते खलु। तत्र सैन्धवपदेन कः अर्थः ग्राह्यः इति पदार्थतात्पर्यग्राहकं भवति प्रकरणादिकम्। एवञ्च प्रकरणेन तत्र पदस्य अस्य इदानीं यदि भोजनप्रकरणे भोजनसन्दर्भे इदं वाक्यम् उच्चारितं सैन्धवमानय इति, तदा अत्र सैन्धवपदेन लवणः अभिप्रेतः। एवञ्च लवणानयनं वाक्यार्थः इति निश्चयो भवति खलु। तत्र इदं
तात्पर्यज्ञानं भवति। अस्तु, कुत्रचित् पित्रा एकं वाक्यं प्रयुक्तं, द्विषं भुङ्क्ष्व इति वाक्यं प्रयुक्तं पुत्रं प्रति। अयं किमपि अनुमतिं प्रष्टुं पृच्छति, वदति एवं तस्य गृहे भोजनार्थं गच्छामि, तर्हि पितुः इदं वाक्यमस्ति विषं भुङ्क्ष्व इति। तर्हि अस्य वाक्यस्य कोऽर्थः? विषं भुङ्क्ष्व, विषभोजनं कुरु, विषभोजनमेव तव इष्टसाधनम् इति अर्थः भवति वा? नास्ति। एवं न वक्तुं शक्नोति। आप्तः इति कृत्वा तत्र यः पुत्रादिः अस्ति तद्वाक्यं शृणोति, सः किम् अवगच्छति? मया यत् कार्यं कर्तुम् आरब्धं तन्न कर्तव्यम् इति तस्य अभिप्रायः, पितुः अभिप्रायः। नाम तद्गृहे भोजनं न कर्तव्यम् इति अभिप्रायः इत्येवम् उच्यते खलु। इदं तात्पर्यम् अनेन तात्पर्येणैव सः विषं भुङ्क्ष्व इति उक्तवान्। इदं तात्पर्यं कथम् अवगतं? प्रकरणादिना अवगतं। प्रकरणादिना तत्र उपक्रमोपसंहारो इत्यादीनाम् उपयोगः नास्ति। किन्तु प्रतिवाक्यं शाब्दबोधः एवं रीत्या जातः। इदमपि स्मर्तव्यं। पूर्वं सैन्धवमानय इत्यत्र सैन्धवपदस्य तात्पर्यविषयीभूतः अर्थः न ज्ञातश्चेत् तदानीं शाब्दबोधः यथार्थशाब्दबोधो न भवति। द्वितीयस्थले विषं भुङ्क्ष्व इत्यत्र तात्पर्यज्ञानं नास्ति चेत्, वाक्यार्थतात्पर्यं न ज्ञातं चेत् तदापि यथार्थज्ञानं न भवति। तत्र एतेषाम् उपयोगः नास्ति इति मया उक्तम्। एतेषाम् उपयोगः कदा भवति? यत्र पदतात्पर्यं ज्ञातं, वाक्यतात्पर्यमपि ज्ञातम्, एवञ्च वाक्यात् यथार्थशाब्दबोधो निष्पन्नः। बहूनि सन्ति वाक्यानि, एवं बोधजनकानि वाक्यानि। सर्वेषाम् अपि वाक्यानां बोधो जातः। प्रतिवाक्यं यो यः अर्थः यथा अवगन्तव्यः तथा अवगतम्। इतः परम् अस्मिन् वाक्यसन्दर्भे प्रधानप्रतिपाद्यं किम्? बहवः विषयाः प्रतिपादिताः, किन्तु प्रधानं किम्? एतन्निर्णयार्थम् एतेषां षण्णां तात्पर्यलिङ्गानाम् उपयोगः। एतत् मया किमर्थं एतावत् पुनः पुनः उच्यते इत्युक्ते, अन्यत्र झटिति तात्पर्यलिङ्गम् इति इदं न प्रदर्शनीयम् इति। एतत् तात्पर्यलिङ्गम् उपयुज्य अस्मिन् वाक्ये आरम्भे एवं वर्तते तस्मात् अयमेव अर्थः इति न वक्तव्यम्। एतदर्थम् उच्यते। अस्य मया एकम् उदाहरणं प्रदर्श्यते। परार्थानुमानम् इति नैयायिकाः वदन्ति। परं प्रति अनुमितिं जनयितुं, नाम शाब्दबोधं जनयितुं न, शाब्दबोधः पूर्वं भवति। पञ्चवाक्यानि प्रयुञ्जते, पञ्चवाक्यानि श्रुत्वा ततः परम् अनुमितिसामग्री सम्पन्ना इति कृत्वा परस्य अनुमितिर्जायते। प्रत्येकम् एकैकेनापि वाक्येन शाब्दबोधो जायते। पञ्चानामपि वाक्यानाम् एकवाक्यता वर्तते, वाक्यैकवाक्यता वर्तते। ततः परम् अनुमितिसामग्री सम्पत्त्या श्रोतुः अनुमितिर्जायते। तत्र परार्थानुमानम् इति व्यवह्रियते। तत्र कानि वाक्यानि प्रयोक्तव्यानि? पर्वतो वह्निमान् धूमवत्वात्, यो यः धूमवान् स वह्निमान् यथा महानसम् तथा चायम्। नाम धूमवांश्चायम् अथवा वह्निव्याप्य धूमवांश्चायम्, तस्मात् पर्वतः वह्निमान्। पञ्चवाक्यानि जातानि वा? एवं पञ्च अवयवाः सन्ति। इदानीम् अत्र प्रतिवाक्यम् अपुनरुक्तः अर्थः वर्तते। प्रथमवाक्येन प्रतिज्ञा कृता, परन्तु तदा आकाङ्क्षा भवति कथं भवता वक्तुं शक्यते, तस्य हेतुः कः? तत्र किं प्रमाणं? पर्वतो वह्निमान् इत्यत्र तदा धूमवत्वात् इति हेतुं ज्ञापयति इदं वाक्यं। तर्हि धूमवत्वमस्तु, तावता कथं भवति? वह्निः अस्ति इति कथं निर्णयः? एतदर्थम् अग्रे व्याप्तिप्रदर्शनार्थं तृतीयं वाक्यम् आयाति। यदा व्याप्तिः ज्ञाता तर्हि व्याप्तिविशिष्टस्य हेतोः पक्षे सत्वबोधनार्थं चतुर्थं वाक्यमस्ति। ततः परम् अन्ते निर्णयः क्रियते, तस्मात् पर्वतः वह्निमान् इति। तर्हि इदानीं किं जातम्? अत्र
पंचसु वाक्येषु पंचभिर्वाक्यैः प्राधान्येन प्रतिपाद्यः अर्थः कः? किं पर्वतस्य वह्निमत्वम् अथवा धूमवत्वम् अथवा धूमे वह्निव्याप्तिः किं किम् अत्र विशिष्य प्रतिपाद्यम्? एकैकेनापि वाक्येन एकैकः अर्थः प्रतिपाद्यते, बहवः अर्थाः सन्ति, परन्तु इदम् एकवाक्यम् इति यदा उच्यते भिन्नं भिन्नं वाक्यं विषकलितं चेत् अस्माकं चिन्ता न भवति। यदा वाक्यानां परस्परसम्बन्धार्थता वर्तते, वाक्यैकवाक्यता वर्तते, तदा अत्र प्राधान्येन प्रतिपाद्यो विषयः कः इत्येवम् अस्माकं जिज्ञासा भवति। तदा पश्यतु किम् उपक्रान्तं पर्वतो वह्निवान् तदेव उपसंह्रियते, पश्चात् अपेक्षितांशम् उक्त्वा अन्ततः तदेव उपसंह्रियते, तस्मात् पर्वतो वह्निवान्। सम्यक् जातं। तर्हि उपक्रमोपसंहारयोः ऐकरूप्यात् पर्वते वह्निमत्वं ज्ञापयितुम् इमानि पञ्चवाक्यानि प्रणीतानि। एतेषां पञ्चानां वाक्यानां प्रधानप्रतिपाद्यविषयः पर्वते वह्निमत्वम् इदं ज्ञातुं शक्यते खलु। एवञ्च उपक्रमोपसंहारयोरैकरूप्यम् इति यदस्ति तेन समग्रवाक्यसन्दर्भस्य प्रधानप्रतिपाद्यम् इदमेव इति निर्णीयते। अत्र उपक्रमोपसंहार ऐकरूप्यमादाय अत्र प्रत्येकं सर्वस्यापि वाक्यस्य पर्वतो वह्निवान् इत्येव अर्थः इति न वक्तव्यम्। प्रत्येकं भिन्नभिन्नवाक्यार्थः वर्तते। स्वार्थबोधे समाप्तानि सर्वाणि वाक्यानि, परन्तु तेषां परस्परं सम्बन्धो अस्ति। एवञ्च परस्परसम्बन्धयुक्तानि वाक्यानि संगृह्य एकः समूहः सम्पादनीयः। यथा तत्र प्रत्याहारः क्रियते खलु आदिरन्तेन सहेता, तत्र कः आदिः कः अन्तः इत्युक्ते अस्माकम् अपेक्षितसमूहः तत्र कल्पनीयः। तस्मिन् समूहे अयम् आदिः अयम् अन्तिमः एतद् योजयित्वा प्रत्याहारः क्रियते खलु। तथा परस्परसम्बन्धः यत्र यत्र वर्तते इति तादृशानि वाक्यानि सङ्कलय्य तत्र प्रारम्भे किं वर्तते अन्ते किं वर्तते इति दृश्यते चेत् तेन समग्र सन्दर्भे प्रधानप्रतिपाद्यं किम् इति निर्णेतुं शक्यते। तत्र अस्य उपयोगः करणीयः। एवञ्च उपक्रमोपसंहारौ एकं तात्पर्यलिङ्गं भवति अस्मिन् अर्थे। अनन्तरं गच्छामः अग्रे। तदेव मया विवृतं। लोके हि वक्ता यम् अर्थं प्रतिपादयितुमिच्छति तमेवार्थम् आदौ उपक्रम्य तदपेक्षितम् अर्थकलापं मध्ये प्रतिपाद्य अन्ते तमेवार्थम् उपसंहरति इति दृष्टम् इति। मया न पठ्यते, अस्य अपेक्षा नास्ति, स्वयमेव द्रष्टुं शक्यते। अस्तु, अभ्यासः। अभ्यासः कथं लिङ्गं भवति? तात्पर्यज्ञापकः। अत्रापि तादृशमेव प्रकरणं स्वीकार्यम्। तस्मिन् एकस्मिन् प्रकरणं नाम वाक्यसमूहः, अनेक वाक्यसमूह परस्परसम्बद्धः इति आवश्यकं। सम्बन्धरहितानां वाक्यानां समूहः न। अत एव एतेषां लिङ्गानाम् उपयोगकाले एतानि सर्वाण्यपि वाक्यानि सम्बद्धार्थानि वर्तन्ते। नाम वाक्यैकवाक्यता निर्णीता भवेत्। यत्किञ्चित् वाक्यं मध्ये प्रविश्य वर्तते चेत् सर्वं विषयलितं, तदानीम् अस्य न्यायस्य उपयोगः न भवति। किन्तु वाक्यैकवाक्यतया सम्बद्धानि बहूनि वाक्यानि सन्ति। तत्र अस्माभिर्दृश्यते कदाचित् इदमपि लिङ्गं स्यात्, एक एव अंशः पुनः पुनः आगच्छति। अनन्यपर पुनः श्रवणम् इति भवद्भिः इदम् अवगन्तुं शक्यते। यदा कस्यचित् प्रवचनं शृणुमः तदा तस्मिन् प्रवचने भवद्भिः एकः विषयः बहुवारम् उच्यमानः श्रोतुं शक्यते। गीताप्रवचनं क्रियते। गीताप्रवचनावसरे तस्मिन् प्रवचने अस्माभिः इदं युतम् आत्मा नित्यः अस्ति इति बहुवारम् उक्तं। तर्हि बहुवारम् उक्तं चेत् तर्हि तेन अस्माभिः अवगन्तुं शक्यते इदं तत्र तात्पर्यविषयः इति। अस्तु, बहुवारम् उक्तम् इत्येतावता तत् तात्पर्यविषयः इति ज्ञातुं शक्यते वा? तदा तत्र इदं किं प्रयोजकहेतुः वर्तते। किमर्थं वक्ता तमर्थं पुनः पुनः कथयति, मध्ये मध्ये पुनः पुनः तं किमर्थं स्मारयति तमेवार्थं? पुनरुक्तिदोषः खलु भवति। अन्यथा
एवञ्च पुनरुक्तिदोषं वारयितुं सा पुनः पुनः कथयति चेत् तत्र किञ्चित् समाधानं वक्तव्यं किल। तदा उच्यते वक्तुः स्वाभाविकम् इदं मनसि एवं वर्तते, कदाचित् इमं विषयम् एते अश्रद्धया विस्मरेयुः श्रोतारः, परन्तु न विस्मर्तव्यम्, अयं तु प्रधानविषयः इति कृत्वा पुनः पुनः अभ्यासं करोतु। अभ्यासे क्रियमाणे तस्मिन् अभ्यस्यमाने अर्थे वक्तुः आदरः ज्ञायते, आदरविशेषः। एकम् उदाहरणं निरुक्तकारैः अत्र प्रदर्शितं, निरुक्ते वर्तते अभ्यासे हि भूयांसमर्थं मन्यन्ते। उदाहरणं वर्तते अहो दर्शनीया, अहो दर्शनीया। एकवारम् अहो दर्शनीया इति यदुक्तं तदेव अहो दर्शनीया इति द्विवारम् उक्तं। कदाचित् अस्माभिः इदम् उच्यते आश्चर्यम् आश्चर्यम् आश्चर्यमिति एकवारम् उक्ते पर्याप्तं, तदेव आश्चर्यं पुनः किमर्थम् उच्यते इत्युक्ते तत्र अतिशयं द्योतयितुम्। अहो दर्शनीया इत्युक्ते दर्शनीयत्वं केवलं ज्ञायते, परन्तु अहो दर्शनीया इति बहुवारम् उच्यते चेत् तत्र अतिशयः ज्ञायते, आदरविशेषः। एवम् आश्चर्यम् इत्युक्ते इदम् आश्चर्यं सामान्य आश्चर्यं नास्ति, बहु विशिष्टम् आश्चर्यम् इति ज्ञायते। तद्वत् यः विषयः पुनः पुनः अभ्यस्यते, वक्तुः तस्मिन् अभ्यस्यमाने अर्थे आदरः अस्ति इति ज्ञायते। अतः यः प्रधानः अर्थः प्रतिपाद्यः अर्थः तत्रैव आदरो भविष्यति वक्तुः। अतः इदम् अभ्यासमपि तस्मिन् विषये समग्रप्रकरणस्य वाक्यसन्दर्भस्य प्राधान्येन प्रतिपाद्यत्वरूपं तात्पर्यं ज्ञापयति। इदं सामान्यतः अवगन्तुं शक्यते। अभ्यासः जातः। इतः परं वर्तते अपूर्वता, फलम्, उपपत्तिः इति। एतत्त्रयं वयं पृथक् कुर्मः, अर्थवादं पश्यामः। यतः अत्र षट्सु लिङ्गेषु शब्दं दृष्ट्वा ज्ञातव्यानि लिङ्गानि, वाक्यमेव दृष्ट्वा ज्ञातव्यानि लिङ्गानि त्रीणि शब्दनिष्ठानि इति उच्यन्ते। अनन्तरम् अवगतः यः अर्थः अस्ति तस्मिन् अर्थे विशेषणतया ज्ञातव्यानि अङ्गानि त्रीणि। मया इदानीं शब्दनिष्ठानि लिङ्गानि वर्ण्यन्ते। उपक्रमोपसंहारः इत्युक्ते वाक्यं दृष्ट्वा एव अस्माभिः उपक्रमेपि वर्तते इति ज्ञातुं शक्यते, उपक्रमे उपसंहारे। अभ्यासोऽपि तथा। एवमेव अर्थवादः इति एकं वर्तते। यस्यार्थस्य स्तुतिः निन्दा वा क्रियते सः अर्थः उपादेयतया हेयतया वा वक्तुः अभिप्रेतः इति जनाः स्वभावतः अवगच्छन्ति। एकस्मिन् प्रवचने कश्चित् वेदान्ती कर्मानुष्ठातॄणां कृते तथा उपहासं करोति, निन्दां करोति। किमर्थं निन्दां करोति इत्युक्ते तत्र कर्मानुष्ठानं निन्दितुमिति न, तेन प्रतिपाद्यः यः विषयः अस्ति आत्मज्ञानम् इति, तस्य ज्ञानस्य स्तुत्यर्थं करोति। एवञ्च यत्र निन्दां करोति अस्माभिः जागरूकतया स्वीकर्तव्यं। यत्र विधेयस्य स्तुत्यर्थं परस्य निन्दा क्रियते तत्र सा निन्दा स्तुत्यर्था भवति। आत्मज्ञानं सम्पादनीयम् इति प्रधानविषयः आरब्धः। एतदर्थं तत्र कर्मणा फलं सर्वं नश्वरं भवति, तेन प्रयोजनं नास्ति, सा किमपि न जानाति, मूढः भवति, एवं रीत्या निन्दा क्रियते चेत् एवं सा मूढो भवति इति ग्रहणार्थम् इयं निन्दा न, आत्मज्ञानं सम्पादनीयम् इति तत्र तात्पर्यं ज्ञापयितुम् एवं निन्दा क्रियते। एवञ्च निन्दा वा भवतु, कदाचित् स्तुतिः क्रियते, आत्मा ज्ञातं चेत् सर्वं ज्ञातं, ततः परं ज्ञातव्यं किमपि नावशिष्यते। यज्ज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अवशिष्यते, गीतावाक्यम्। एतदेकं ज्ञातं चेत् ततः परम् अन्यत् किमपि ज्ञातव्यं नावशिष्टम्। एकविज्ञानेन सर्वविज्ञानं जातम्, इतः परं किमपि ज्ञातव्यं नास्ति। एवं किमुच्यते? स्तुतिः, ज्ञानस्य स्तुतिः। एवं स्तुतिः क्रियते चेत् किं ज्ञायते? अत्र प्रतिपाद्यं तत्त्वं तदेव। आत्मज्ञानस्य प्राधान्यं वर्तते, तदेव अत्र प्रतिपाद्यं तस्मिन् प्रकरणे। अन्यत्र कर्मकाण्डे एवमपि स्यात्, आत्मज्ञानेन प्रयोजनं नास्ति, आत्मज्ञानेन मोक्षो भवति इति उच्यते। तत्तु अत्यन्तम् अशुद्धं। ज्ञानमात्रेण यदि मोक्षः स्यात् तर्हि इदानीं बहवः ज्ञानिनः ज्ञातारः सन्ति, वेदान्तं
वेदान्तप्रवचनं कुर्वन्ति तेषां मोक्षो न जातः अतः कर्मैव अनुष्ठातव्यम् इति अन्यस्मिन् सन्दर्भे स्यात्। तर्हि तत्र इदम् अर्थवादविधया कर्मानुष्ठानस्य प्रतिपादने उपयुज्यते। इदं मया किमर्थमुच्यते, एतादृशं विरुद्धं वाक्यद्वयं वैदिकवाङ्मये वा आर्षवाङ्मये वा दृष्ट्वा झटिति अस्माभिः न भ्रमितव्यम्। अत्र महती निन्दा वर्तते, तस्मात् इदं न स्वीकर्तव्यम् इति न चिन्तनीयम्। एतैः लिङ्गैः प्राधान्येन प्रतिपाद्यं किम् इति ज्ञात्वा तत्शेषतया सा निन्दा वा प्रशंसा वा स्वीकर्तव्या अस्ति। अहम् एकम् उदाहरणम् अत्र प्रदर्शयामि। धर्मशास्त्रीयविषयः अयं। तत्र शिवरात्रिः इति प्रसिद्धं व्रतं वर्तते खलु, शिवरात्रिव्रतं। शिवरात्रिव्रतं कदा भवति? शिवरात्रिः इत्युक्ते तस्य चतुर्दशी तिथिः। चतुर्दशी तिथिः यस्मिन् दिवसे अस्ति तस्मिन् दिवसे शिवरात्रिः। परन्तु एवं जातं, पूर्वस्मिन् दिवसेपि चतुर्दशी अस्ति, परस्मिन् दिवसेपि चतुर्दशी अस्ति। पूर्वस्मिन् दिवसे कदा अस्ति? त्रयोदशी पूर्वं वर्तते, पश्चात् चतुर्दशी आयाति। परस्मिन् दिवसे पूर्वं चतुर्दशी अस्ति, पश्चात् अमावास्या आयाति। चतुर्दशी तु दिनद्वयेपि अस्ति। तर्हि कस्मिन् दिवसे शिवरात्रिव्रतम् अनुष्ठेयं? सन्देहो भवति खलु। चतुर्दशी वर्तते, कृष्णचतुर्दशी, तस्मिन् दिवसे। तदा वाक्यानि एवं लभ्यन्ते, त्रयोदशी युक्ता या चतुर्दशी वर्तते तस्याम् अनुष्ठानं कर्तव्यम् इति। तच्छेषतया इदमपि वर्तते, यदि अमावास्यायुक्तचतुर्दश्यां शिवरात्रिव्रतं कश्चित् करोति, सः 60 वर्षसहस्रपर्यन्तं नरके तत्फलं पापभोगं दुःखम् अनुभवति वर्तते वाक्यं। किञ्चित् चिन्तनीयमस्ति मीमांसाशास्त्रानुसारेण। सामान्यतः इदं वाक्यं पश्यामश्चेत् इदं महत्पापं स्यात्। भगवतः पूजनं यदि द्वितीयदिवसे करिष्यति तर्हि भगवतः पूजायाः फलम् एतादृशम् अदृष्टम् अनिष्टम् अनर्थः नरकपातः भवेत्, सम्भवति वा? इदं पूजनं किं तादृशं निषिद्धं? किञ्च पूजनं निषिद्धं न कृतं तत्र। यदि पूजनमेव निषिद्धं स्यात्, निषेधशास्त्रं यदि स्यात्, तदानीम् इयं निन्दा निषेधशेषभूता स्यात्। परन्तु विधिवाक्यप्रकरणमिदं। परन्तु अन्यस्मिन् दिवसे परस्मिन् दिवसे क्रियते चेत्, कथं क्रियते चेत् एवं अनर्थः स्यात् इति उच्यते। तर्हि इदं निषेधफलबोधनार्थम् इदं वाक्यं न आगतं, किन्तु पूर्वस्मिन् दिवसे यत् कर्तव्यमस्ति तत् प्रशस्तम् इति ज्ञापयितुम् आगतम्। दिनद्वये यदा चतुर्दशी अस्ति तदा कस्मिन् दिवसे कर्तव्या इति सन्देहेन भवान् उपस्थितः खलु। तदा पूर्वस्मिन् दिवसे एव इति निर्णये उक्ते भवता एव पृच्छेत, परस्मिन् दिवसे कुतो न? कथं निर्णयः इत्युक्ते का तत्र युक्तिः? एतदर्थं त्रयोदशी युक्त चतुर्दशी यस्मिन् दिवसे वर्तते तस्मिन् दिवसे यदि अनुष्ठानं क्रियते तत् उत्कृष्टं, सः कालः अस्य कृते उत्तमः इति बोधयितुम् अपरः द्वितीयः यः कालः अस्ति सः निन्द्यते। द्वितीयदिने क्रियमाणे नरकः भविष्यति इति तस्य यथार्थः नास्ति। प्रथमदिवसे कर्तव्यम्। यदि एवं न स्यात् तर्हि कस्मिंश्चित् दिवसे त्रयोदशी युक्ता चतुर्दशी नास्ति एव, केवलं परदिने एव चतुर्दशी अस्ति, तत्रापि अन्ते अमावास्या सम्बन्धः आगतः। तर्हि शिवरात्रिव्रतं कदा कर्तव्यं? न कर्तव्यं वा? चतुर्दशी अमावास्यया युक्ता भवति चेत् तर्हि तत् निषिद्धं, तस्मिन् दिवसे शिवपूजने क्रियमाणे नरकपातः इति यदि अर्थः स्यात् तदा किं स्यात्? एवञ्च मीमांसाशास्त्रानुसारेण तत्र विवेचनं कृत्वा अयमर्थः एवं ग्राह्यः अस्ति। तस्मात् इदम् अर्थवादः इति यत् लिङ्गमुक्तं तत् अस्य प्राधान्यं द्योतयितुम् आगच्छति।
अस्य अर्थः साक्षात् यथा शाब्दबोधे भासते तथैव स्वीकर्तव्यः इति नास्ति। एवञ्च यस्यार्थस्य स्तुतिः निन्दा वा क्रियते सः अर्थः उपादेयतया वा हेयतया वा वक्तुः अभिप्रेतः इति ज्ञातुं शक्यते। किमर्थं निन्दा क्रियते? द्वितीयदिनं मास्तु, प्रथमदिनमेव अस्तु, एतदर्थं द्वितीयदिनस्य निन्दा क्रियते, जातम्। अतः अर्थवादः इदमपि पञ्चमं तात्पर्यलिङ्गं भवति। अस्तु, एतावता षट्सु तात्पर्यलिङ्गेषु अस्माभिः त्रीणि तात्पर्यलिङ्गानि अवगतानि। एतैरेव त्रिभिस्तात्पर्यलिङ्गैः वाक्यत्रयाणामपि समुदायः अपेक्षते इति अहं न वदामि। प्रत्येकमपि एभिः त्रिभिः लिङ्गैः वाक्यसमुदायरूपे प्रकरणे प्राधान्येन प्रतिपाद्यं किम् इत्येतन्निर्णयः सम्पाद्यते। वाक्यप्रतिपाद्यं किम् इति निर्णयः अनेन न भवति। अत्र अहम् इदं स्थापयामि। पुनश्च अवशिष्टानि त्रीणि लिङ्गानि तेषां कथम् उपयोगः भवति इति अग्रिमपाठे निरूपयामि। ओम्। धन्यवादः आचार्य। इदानीं परीक्षा अपि भविष्यति, क्विज़् स्थाप्यते। एवं आगामि शुक्रवासरपर्यन्तं तस्य समयः अपि दीयते, तस्य सम्पूर्णतया तत् कर्तुं। नमस्कारः।